हरिः ओम्। सुप्रभातं। नमांसि। स्वस्ति सर्वेभ्यः। 26.200 अब्दे मार्च् मासस्य पञ्चमः दिनाङ्कः, कलियुगाब्दः 527। श्रीविश्वावसु नाम संवत्सरः, उत्तरायणं, शिशिरऋतुः, फाल्गुनः मासः, सौरमानरीत्या कुम्भमासस्य एकविंशं दिनं, कृष्णपक्षः, तिथिः द्वितीया, वासरः बृहस्पतिवासरः, नक्षत्रम् उत्तरफाल्गुणी, योगः शुक्लः, करणं गरजः, तदुपरि वणिक्। कालस्वरूपस्य भगवतो नारायणस्य परमानुग्रहेण सर्वेषाम् उद्दिष्टकार्यसिद्धिर्भवतु। सर्वेषाम् आयुरारोग्यसौख्यमस्तु। आरब्धकर्माणि शुभपर्यवसायिनी भवन्तु। सत्सङ्गप्राप्तिरस्तु। सर्वे देशसेवासन्नद्धाः, दीनानुकम्पायुक्ताः, दानशीलाः, धार्मिकाश्च सन्तु। शुभदिनम् इति गीर्वाणी।